श्री अंगारक कवच स्तोत्र। अंगारक शक्तिधरो लोहितांगो धरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगनाशनः विद्युत्प्रभो व्रणकर कामदो धनरुत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदन्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवं सर्वं नश्यति पीडा च तस्य ग्रहकृता ध्रुवम्।